ओम श्री गणेशाय नमः। अथ श्री हनुमदष्टोत्तरशतनाम स्तोत्रम्। हनुमानञ्जनासूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंश प्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः
कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार
गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्ता सुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः
राम नाम लसद्व्यक्तो रामायण कथाधृतः रामस्वरूप विलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जना धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर्धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः
पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्ता सुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंश प्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्ता सुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंश प्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः
अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः
बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री
नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृदद्बुधुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जना धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः
भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंश प्रियकरो रणधीरो रयाकरः भरतार्पित संदेशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंश प्रियकरो रणधीरो रयाकरः भरतार्पित संदेशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान्
ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कार्ये जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यो गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कार्ये जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यो गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म
भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च
वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः
वाल्मीकिस्तुतमाहात्म्य विभीषणसुहृदद्बुधुः अनुकम्पानिधिः पंपा तीरचारे प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कार्ये जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्ता सुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्य विभीषणसुहृदद्बुधुः अनुकम्पानिधिः पंपा तीरचारे प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कार्ये जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः
सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो
जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि
ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति हनुमानञ्जनासूनुर् धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्पसौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेददभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारीस्तृणीकृतदशाननः कुल्याकल्पमहाम्बोधि सिंहिकाप्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिषाध्वसनाशनः अस्त्रावध्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्सिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्ग आत्मा मातरिश्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशी कृताखिलजगद्वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृदद्बुधुः अनुकम्पानिधिपम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः
अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति।